हाँ, जय सोमनाथ सर। जय सोमनाथ सर। हाँ, जय सोमनाथ, जय सोमनाथ। हाँ सर, तो आरंभ करें। आरंभ। जय सोमनाथ। अस्माकं मध्ये समुपस्थिताः वर्तन्ते मान्याः आचार्याः भरतभूषण त्रिपाठी महोदयाः। एतेषां विषयः वर्तते भूतिटीका। भूतिटीका टीका वर्तते परिभाषेन्दुशेखरस्य उपरि। यथा मया ज्ञातं यत् मान्यानां विषयः वर्तते, या प्रथमा परिभाषा वर्तते व्याख्यानतो विशेष प्रतिपत्तिर नहि संदेहाद लक्षणम्। इयं परिभाषा वर्तते। तस्याः परिभाषायाः उपरि या भूतिटीका वर्तते, तां भूतिटीकाम् आश्रित्य एतेषां महोदयानाम् अत्र पाठनं भविष्यति। अत्र चतुर्दशसूत्रेषु अन्ये वर्णाः तु तत्विदेव पठिताः वर्तन्ते, किन्तु यः कारः वर्तते तस्य वरसूत्रेपि पाठः वर्तते, तथा च हलसूत्रेपि पाठः वर्तते। एवमेव यः इत्संज्ञकः वर्णः वर्तते णकारः, तस्यापि पाठः अयनसूत्रेपि वर्तते, तथा च लन् सूत्रेपि वर्तते। यथा वयं जानीमः यत् शास्त्रस्य अध्ययनम् अस्माभिः क्रियते शङ्कायाः समाधानाय, किन्तु अत्र तु किं वर्तते, व्याकरणशास्त्रस्य मूलं यः प्रत्याहारः वर्तते, मूलः यः प्रत्याहारः वर्तते, प्रत्याहारस्य ज्ञानाय यानि चतुर्दशसूत्राणि वर्तन्ते तत्रैव शङ्का। तर्हि किम् अस्माभिः शङ्कायाः समाधानाय यत् शास्त्रं वर्तते, तस्य यत् अध्ययनं वर्तते, तस्य शास्त्रस्य अध्ययनम् अस्माभिः कर्तव्यम् अथवा न कर्तव्यम्। यतोहि अत्र तु शास्त्रे एव शङ्का भवति। तर्हि तस्याः समस्यायाः समाधानाय, अस्याः शङ्कायाः समाधानाय प्रथमा या परिभाषा वर्तते, सा परिभाषा वर्तते व्याख्यानतो विशेष प्रतिपत्तिर नहि संदेहाद। अस्याः परिभाषायाः किञ्चित् विशिष्टं महत्त्वं वर्तते। यथा इदानीं ये आधुनिकाः जनाः वर्तन्ते, आधुनिकाः ये विद्यार्थिनः सन्ति, तेषां समक्षं यदि उत्तरद्वयम् आगच्छति, एकम् उत्तरं तर्काधारितं भवति, एकम् उत्तरं शास्त्राधारितं भवति, अथवा व्याख्याधारितं भवति, तर्हि एतेषु तर्काधारितं यत् उत्तरं वर्तते, तम् उत्तरम् अधिकरूपेण विद्यार्थिभिः जनैः स्वीक्रियते। किन्तु व्याख्यानतो विशेषप्रतिपत्तिर्नहि संदेहादलक्षणम्। अत्र अस्याः परिभाषायाः अर्थः वर्तते, अस्याः परिभाषायाः यत् तत्त्वं वर्तते, तत्र एवम् उच्यते यत् तर्काधारितम् उत्तरं वर्तते, तथा च व्याख्याधारितम् उत्तरं वर्तते, अथवा शास्त्राधारितम् उत्तरं वर्तते। तर्हि एतेषु शास्त्राधारितं यत् उत्तरं वर्तते, व्याख्याधारितं यत् उत्तरं वर्तते, शिष्टानं तत् उत्तरम् एव अस्माभिः स्वीकर्तव्यं। तर्हि एतां परिभाषां स्वीकृत्य अस्माकं मध्ये मान्याः परं वैयाकरणाः भरतभूषण त्रिपाठी महोदयाः अत्र समुपस्थिताः वर्तन्ते। एते केन्द्रीयसंस्कृतविश्वविद्यालयस्य यः लखनौ परिसरः वर्तते, तत्र एते आचार्यपदम् अलङ्कुर्वन्ति। तत्र एतेषां नाम वर्तते भरतभूषण त्रिपाठी महोदयाः। भारतम् एतेषां कृते भूषणं वर्तते, तस्मात् कारणात् एतेपि भारतस्य भूषणभूताः सन्ति, स्वनामधन्याः एते वर्तन्ते। अहं स्वागतं करोमि एतेषां व्याख्यानं कर्तुम्। इदमेव उक्त्वा अहम् अत्र विरमामि। जय सोमनाथ। समेषां कृते महोदयानां कृते पुनरेकवारं जय सोमनाथ। जय सोमनाथ। सोमनाथाय नमो नमः। अखंडानंद बोधाय विश्वसंतापहारिणे सच्चिदानंद रूपाय तस्मै श्री गुरवे नमः। ध्वनि आगच्छति? हरि ओम।
आम् अत्र परिभाषेन्दु प्रकरणग्रन्थः अत्र परिभाषायाः व्याख्यानानि वर्तन्ते। तत्र कीदृशी परिभाषा अत्र विवेचिता, यतोहि भगवता पाणिनिना स्वयमेव काश्चित् परिभाषाः कण्ठरवेण उक्ताः। तस्याः परिभाषायाः लक्षणं वर्तते यत् स्वदेशे लक्ष्यासंस्कारकबोधजनकत्वे सति विधिसूत्रैकवाक्यत्वम्। अत्र अस्मिन् ग्रन्थे याः परिभाषाः वर्तन्ते सा परिभाषा पाणिनि उच्चरित परिभाषा नास्ति। कीदृशी परिभाषा वर्तते, तस्याः परिभाषायाः लक्षणं भूतिकारेण भूतिटीकायां स्वयमेव क्रियते। वस्तुतः कस्यापि ग्रन्थस्य यत् मूलतत्त्वं वर्तते तत् तत्त्वं तदेव ज्ञातुं शक्यते यदा तत्र काचित् टीका स्यात्। यदि टीका न भवति तदा तस्य आचार्यस्य किं रहस्यं वर्तते, किं तात्पर्यं वर्तते, आचार्यः किं वक्तुम् इच्छति तद् ज्ञातुं न शक्यते। अतः टीकायाः महती आवश्यकता इति धिया परिभाषेन्दुशेखरस्य भव्यः टीकाः वर्तन्ते। तासु टीकासु भूतिटीका अन्यतमा वर्तते। अत्र या परिभाषाः वर्तन्ते सा परिभाषा ज्ञापकन्यायसिद्धाः परिभाषाः, वाचनिक्यः परिभाषाः अत्र वर्तन्ते। तत्र अत्र समागत परिभाषायाः किं लक्षणं वर्तते तदा टीकाकारेण स्वयमेव प्रतिपाद्यते यत् तानां परिभाषा संकेतग्राहक भिन्नत्वे सति शब्दधर्मिक साधुत्वप्रकारक शास्त्रजन्य अप्रामाण्य ज्ञानानास्कन्दित बोधे सहकारित्वेन मुनि अभिप्रेतत्वे सति पाणिनि उच्चरित भिन्नत्वं परिभाषात्वम्। तत्र संकेत ग्राहक भिन्नत्वे सति शब्दधर्मिक साधुत्व प्रकारक शास्त्रजन्य अप्रामाण्य ज्ञानानास्कन्दित बोधे सहकारित्वेन मुनि अभिप्रेतत्वे सति। यथा षष्ठीय स्थाने योगा तस्मिन्निति निर्दिष्टे पूर्वस्य या परिभाषा वर्तते सा परिभाषा शब्दधर्मिक साधुत्व प्रकारक शास्त्र जन्य प्रामाणिक बोधे सहकारित्वेन तस्य उपयोगिता भवति। परञ्च तत्र पाणिनि उच्चरितत्वं विद्यते। एवमेव संज्ञासूत्रेपि यत् शास्त्रजन्यबोधः भवति तस्मिन् बोधे तस्य प्रामाणिकत्वं वर्तते। लक्ष्यसंस्कारे तस्य शास्त्रत्वसम्पादने तस्य उपयोगिता वर्तते। यतोहि यथा इको यणचि इति सूत्रं
शास्त्रं नास्ति यदि तस्मिन्निति निर्दिष्टे पूर्वस्य अस्य सूत्रस्य प्रवृत्तिः न स्यात्। यतोहि तदा सन्देहयुक्तम् अप्रामाणिकं ज्ञानं भवति। यदा तस्मिन्निति निर्दिष्टे पूर्वस्य अनेन सूत्रेण इको एणचि इति सूत्रस्य एकवाक्यता भवति, तदा इदं शास्त्रं भवति। अनेन अप्रामाणिक ज्ञानानास्पन्दित अत्र शास्त्रे बोधजनकता भवति, तदेव अत्र शास्त्रत्वं समायाति। अतएव तथैव परिभाषेन्दुशेखरेऽपि या शास्त्रत्व नामकं प्रथमं प्रकरणं विद्यते। तत्र समागताः याः परिभाषाः वर्तन्ते ताः सर्वाः शास्त्रत्वं सम्पादयन्ति। अतः यतोहि अस्याः परिभाषायाः एव प्राथम्येन निरूपणं वर्तते, तत्रापि कारणं वर्तते। यतोहि अनया परिभाषया शास्त्रत्वं सम्पाद्यते। यदा शास्त्रत्वं जायते तदा शास्त्राणां परस्पर बाध्यबाधक भावः भवति। अतएव शास्त्रत्व सम्पादन अनन्तरं बाधशास्त्रम् आरभते। अतः तस्य अभ्यर्हितत्वात् आदौ तस्य उल्लेखः आवश्यकः वर्तते इति धिया। तथापि शास्त्रत्व सम्पादनेऽपि प्राथम्येन व्याख्यानतो विशेष प्रतिपत्तिः नहि सन्देहाद् अलक्षणम् अस्याः परिभाषायाः निरूपणम् अस्यापि प्राथम्यं वर्तते। यतोहि लण् अ इ उण् इति सूत्रम् आश्रित्य इयं परिभाषा प्रवर्तते। महेश्वरकृत अनुबन्धम् आश्रित्य इयं परिभाषा वर्तते। अतः महेश्वरकृत अनुबन्धम् आश्रित्य अत्र मङ्गलमपि जायते इति धिया। अतः इयं परिभाषा प्राथम्येन अत्र आचार्यैः श्रीमद्भिः नागेशैः अत्र उद्धृता। अत्र सन्देहः जायते। कीदृशः सन्देहः? सन्देहः कः? तत्र सन्देहः तत्रैव भवति यत्र विरुद्धकोटिद्वयावगाहि ज्ञानं भवति, तद् ज्ञानमेव सन्देहः। अयम् अस्थाणुः पुरुषो वा इति सन्देहः जायते। तत्र सन्देहे सति निर्णयः कर्तव्यः। सन्देहः वर्तते। कः सन्देहः? भगवता पाणिनिना यद् अ इ उण् ऋल् इति सूत्रम् उक्तं, तत्र अ इ उण् वस्तुतः अ इ उ इति साक्षात् वेदः वर्तते। न केनापि इमे वर्णाः उपदिष्टाः। तथापि तत्र यः अनुबन्धः वर्तते, सः अनुबन्धः महेश्वरेण कृतः। अतः अयम् अनुबन्धः माहेश्वरः इति अस्माभिः उच्यते। अतः अत्र माहेश्वर अनुबन्धम् आश्रित्य सन्देहः जायते। यतोहि अत्र चतुर्दशसु सूत्रेषु ऋकारद्वयस्य उपादानं कृतं। लण् इत्यत्र ऋकारः,
अ इ उण् इत्यत्र णकारः तत्र यदा प्रत्याहारः भवति तत्र अण् इति एकः प्रत्याहारः द्वितीयः लणपर्यन्त ये वर्णाः तेषां बोधकः एकः अण् प्रत्याहारः एकः प्रत्याहारः अ इ उ इति त्रयाणां वर्णानां बोधकः एकः प्रत्याहारः चतुर्दशवर्णानां बोधकः इति तत्र प्रत्याहार कथनेन प्रत्याह्रियन्ते संक्षिप्यन्ते वर्णाः अनेन इति प्रत्याहारः अत्र अणप्रत्याहारविधायकं सूत्रं वर्तते आदिरन्त्येन सहेता तत् आदिरन्त्येन सहेता अन्त्येन इता सह आदिः मध्यगानां स्वस्य च संज्ञा स्यात् स्वस्य च बोधकः भवति अत्र अस्मिन् अर्थेऽपि सन्देहः भवति अस्य अर्थस्य अवबोधः तदेव भवति यदा टीकायाः सम्यक्तया अध्ययनं स्यात् यतोहि आदिरन्त्येन सहेता अन्त्येन इता मध्यगानां स्वस्य च संज्ञा स्यात् इति कथनेन अर्थस्य स्फीततया बोधो न जायते तत्र स्फीततया बोधः तदैव भवति यदा अस्य कश्चन परिष्कृतः अर्थः स्यात् यतोहि यथा आदिरन्त्येन सहेता अन्त्येन इता सह तत्र संज्ञाविधायकं सूत्रमस्ति उपदेशे अजनुनासिक उपदेशावस्थायां तस्य संज्ञा भवति यदा अण् प्रत्याहारः निर्मीयते या इको यणचि इति सूत्रं वर्तते तत्र इको यण् अच् इति त्रयः प्रत्याहाराः सन्ति अत्र इक् इत्यत्र यः ककारः वर्तते सः इत्संज्ञकः नास्ति तर्हि कथम् इत्संज्ञकः नास्ति यतोहि उपदेश अवस्थायाम् अन्त्यस्य हलः इत्संज्ञा भवति इको यणचि इत्यत्र इक् यण् अच् इति उपदेशः नास्ति कथम् अत्र उपदेशत्वं नास्ति उपदेशः कः तत्र अज्ञात स्वस्वरूप ज्ञापकोच्चारण विषयः उपदेश पदार्थः अत्र इक् कथनेन स्वरूपस्य बोधो न भवति अपितु तद्वाच्ये निरूढा लक्षणा वर्तते इक् इति संज्ञिनं बोधयति तर्हि इक् स्वस्वरूप इत्यत्र बोधकत्वाभावात् अत्र इक् इति उपदेशः नास्ति उपदेशत्वाभावात् हलन्त्यम् अस्य सूत्रस्य प्रवृत्तिर्न भवति अस्य सूत्रस्य प्रवृत्तेः अभावात् इक् कथनेन अन्त्येन इता सह आदिः इक् न भवति तर्हि अत्र इको यणचि इति कथनेन इक् यण् अच् इति प्रत्याहाराणां ग्रहणं कथं भवेत् तदा आदिरन्त्येन सहेता अस्य सूत्रस्य परिष्कृतः अर्थः भूतिकारेण कृतः यत् अन्त्येत सदृशेन सहित आदिसदृशः स्वघटकानुयोगिक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ अन्तता निरूपकस्य स्वघटकानुयोगिक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ आदिता निरूपकस्य समुदायस्य घटकानां संज्ञा इति अत्र यथा इको यणचि इत्यत्र अचि इति पदं वर्तते तत्र अन्त्ययित अच घटक चकारः सूत्र घटक यः अच शब्दः तत्र यः चकारः सः अन्त्ययित नास्ति तथापि तत्र अन्त्यपदेन अन्त्य इत सदृशेन तत्र अन्त्य शब्दः अन्त्य
इत सदृश बोधकः। अतः अन्ते इति वर्तते एयौ च घटकचकारः। यतोहि अयम् उपदेशः अयूण ऋलृक् इति उपदेशः वर्तते। कथम् अयम् उपदेशः? इको यणचि इक यण अच इति उपदेशः नास्ति। यतोहि अ इ उण् ऋलृक् इति व्याः स्वस्वरूपस्य बोधकानि इमानि सूत्राणि। इमानि सूत्राणि अर्थान् न बोधयन्ति, स्वरूपाणि बोधयन्ति। अतः अत्र उपदेशत्वं वर्तते। उपदेशत्वात् इको यणचि अच घटक चकारः एयौ च यः चकारः इत्संज्ञकः वर्तते तत्सदृशः अच घटक चकारः। तर्हि अन्तेत सदृशः यः अच घटक चकारः तत्सहितः आदिः आदिः वर्तते अ इ घटक अकारः तत्सदृशः अच घटक अकारः। अतः सादृश्यत्वेन अन्त्येत सदृश चकारः तत्सहित आदि सदृशः अच इति वर्तते। सः अच कस्य बोधकः भवति? इको यणचि समागत अच कस्य बोधकः भवति? तदा उच्यते स्वघटकान् यौगिक सादृश्य प्रतियोगित्वेन विवक्षित। यत्र सादृश्यं भवति तत्र सादृश्यस्य कश्चन प्रतियोगी भवति, कश्चन अनियोगी भवति। तत्र यथा एयौ च घटक चकार सदृशः अच घटक चकारः, तत्र सादृश्यस्य प्रतियोगिता ए औच घटक चकारे वर्तते। अनियोगिता अनियोगिता अच घटक चकारे वर्तते। यतोहि यस्य सादृश्यं तत्र प्रतियोगिता, यत्र च सादृश्यं तत्र अनियोगिता। अतः एयौ च घटक चकारः प्रतियोगी वर्तते सादृश्यस्य, अथ च इको यणचि घटक अच घटक यः चकारः सः सादृश्यस्य अनियोगी वर्तते। तर्हि अत्र स्वपदेन गृह्यते अच इति समुदायः। स्वघटकानुयोगिक स्व अच पदम तद घटक यः चकारः स चकारः अनियोगी वर्तते। एवमेव आदि सदृशः यः अच घटक अकारः, तर्हि अयुण अकारः सादृश्यस्य प्रतियोगी वर्तते, अच घटक अकारः सादृश्यस्य अनियोगी वर्तते। तस्मात् अत्र अयं परिष्कारः चरितार्थो भवति। स्वघटकानुयोगिक स्वपदेन अच इति गृह्यते। तद् घटक अनियोगिक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ अंतता निरूपकस्य एकं दलम्। यथा अच इति चकारः गृह्यते, स्वघटक अनियोगी चकारः, तत् अनियोगिक सादृश्यं कुत्र वर्तते? तत्र अनियोगिक सादृश्यं ए औच घटक चकारे। तत्र स्वघटकानियोगिक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ आदिता निरूपक समुदायः। तत्र निरूपकता वर्णनिष्ठ या आदित्वं वर्तते तस्य आदित्वस्य निरूपकः यत्र अन्तः भवति, आदिः भवति, तत्र अन्तस्य आदेः कश्चन निरूपकः भवति। तर्हि अन्त इत्यस्य निरूपकः आदि इत्यस्य निरूपकः कश्चन समुदायो भवति। अतः वर्णनिष्ठ अन्तता निरूपकः समुदायः वर्तते। एवमेव स्वघटकानुयोगिक यद् द्वितीय दलं वर्तते अत्रापि स्वपदेन अच इति गृह्यते। स्वघटक यः अच घटक अकारः सः अनियोगी अस्ति यस्य सादृश्यस्य। तर्हि स्वघटक अकारः
सह अनियोगी वर्तते सादृश्यस्य तत् अनियोगिक सादृश्य प्रतियोगित्वेन विवक्षित वर्णः वर्तते अयुण घटक अकारः तत्र आदिता वर्तते केन संबंधेन स्वरूप संबंधेन यथा अयुण घटक अकारे प्रतियोगिता वर्तते स्वरूप संबंधेन अच घटक अकारे अनियोगिता वर्तते स्वरूप संबंधेन एवं अण घटक अकारे प्रतियोगितापि स्वरूप संबंधेन वर्तते कस्य प्रतियोगिता सादृश्यस्य प्रतियोगिता तस्मात् स्वघटकानियोगिक सादृश्य प्रतियोगित्वेन वर्णनिष्ठ या आदिता तादृश आदिता निरूपकः समुदायः तत्र समुदाय घटक ये वर्णाः तेषां वर्णानाम् अच इति संज्ञा अर्थात तेषां वर्णानाम् अच इति बोधकः अयम् अर्थः तदैव भवति परिष्कृतो भवति यदा अस्य बोधकः कश्चन परिष्कृतः अर्थः स्यात् अतः भूतिकारेण अतीव आदिरन्त्येन सहिता इत्यस्य अर्थः परिष्कृतः यस्मात् यः मूल पदार्थः तस्य प्रामाणिकतया बोधो जायते अत्र उच्यते यत् अयुण लण अत्र लण अ इउण सूत्रयोः ळकारद्वयस्यैव उपादानेन अण इण ग्रहणेषु संदेहात् अनिर्णयः अत आह अत्र पंक्तिः वर्तते लण अ इउण सूत्रयोः ळकारद्वयस्य तत्र अ इउण च इति लण अ इउणो लण अ इउणौ लण अ इउणौ सूत्रे लण अ इउण सूत्रे इति लण अ इउण सूत्रे तयोः लण अ इउण सूत्रयोः अयम् अनेन समासः अथवा लण च अ इउण सूत्रं च इति लण अ इउण सूत्रे तयोः लण अ इउण सूत्रयोः तत् अत्र द्वन्द्वः वर्तते द्वन्द्वः सह विवक्षायां भवति सह विवक्षानाम् एक धर्मावच्छिन्नस्य एक धर्मावच्छिन्न संसर्गेण एक धर्मावच्छिन्ने अन्वयः अस्यां पंक्तौ लण अ इउण सूत्रयोः इति समुदायस्य कुत्र अन्वयः क्रियते ळकारद्वयस्य ळकारद्वये तत्र यथा धव खदिरौ छिन्धि अत्र समासः वर्तते धव खदिरौ इत्यत्र इतरेतरयोः द्वन्द्वसमासः यतोहि धव खदिरत्वावच्छिन्न समुदायत्वावच्छिन्न समुदायस्य कर्मत्व संसर्गेण छिन्धि पदार्थे अन्वयः अस्ति नियमः यदि समुदायस्य अन्वयः अन्यस्मिन् भवति तदा समस्त घटक पदार्थस्यापि स्वातन्त्र्येण एकस्याम् अन्वयः स्यात् यथा धव खदिरौ छिन्धि इत्यत्र छेदनक्रियायां समुदायत्वावच्छिन्न समुदायस्य अन्वयः भवति तथैव स्वातन्त्र्येण धव पदार्थस्यापि छेदनक्रियायाम् अन्वयः अथ च खदिर पदार्थस्यापि छेदनक्रियायाम् अन्वयः तदेव साहित्यं भवति समुदायस्य अथ च पृथक् पृथक् स्वतंत्र पदार्थस्यापि छेदनक्रियायाम् अन्वयः स्यात् तथैव अत्रापि लण अ इउण सूत्रयोः इत्यत्र द्वन्द्वसमासः वर्तते अस्य लण अ इउण सूत्रयोः इत्यस्य अन्वयः कुत्र क्रियते ळकारद्वयस्य ळकारद्वये अन्वयः क्रियते तत्र लण अ इउण सूत्रयोः ळकारद्वये अन्वयः भवितुं न शक्नोति कथं न भवितुं शक्नोति यत् पृथक् पृथक् रूपेण समुदित रूपेण तु भवति यथा धवखदिरौ इत्यस्य छेदनक्रियायां स्वातन्त्र्येण अन्वयः भवति
पार्थक्येनापि अन्वयः भवति धौ पदार्थस्य खदिर् पदार्थस्य छेदनक्रियायां, परञ्च अत्र तथा नास्ति। अत्र समुदायस्य अन्वयः जातः, परञ्च लण् इति पदार्थस्य स्वातन्त्र्येण ळकारद्वये अन्वयः भवितुं न शक्नोति। कथं? लण् इति ळकारद्वयस्य, तत्र लण् इत्यत्र ळकारद्वयमेव नास्ति। तर्हि अत्र अस्माकं समक्षमपि छात्रः वर्तते, अतः अहं तमपि वीक्ष्य वदामि। अत्र समक्षम् अत्रापि आन्लैन् माध्यमेन अनेके विद्वांसः छात्राः दरीदृश्यन्ते। तान् वीक्ष्य अथ च अस्माकं समक्षमपि प्रकोष्ठेऽपि छात्राः वर्तन्ते, अतः मध्ये मध्ये तान् अपि पश्यामि। तर्हि उभयत्र स्वातन्त्र्येण उभयोः अन्वयः न भवति। समस्त घटकपदार्थस्य लणपदार्थस्य ळकारद्वये अन्वयः न भवति, अथ च अयुण् सूत्रद्वये अयुण्पदार्थस्यापि सूत्रद्वये अन्वयः न भवति। तर्हि कथम् अत्र द्वन्द्वसमासः? कथम् इयं पङ्क्तिः साध्वी स्यात् लण् अयुण् सूत्रयोः ळकारद्वयस्य अत्रैव सन्धेः? तदा भूतिकारेण उच्यते यत् अत्र ळपदं विद्यमान ळकार परम्, तत्र ळकारद्वयस्य इति समुदायः न गृह्यते। लण् अयुण् सूत्रयोः ळकारद्वये अन्वयः न क्रियते। कुत्र अन्वयः क्रियते? ळकार, यः ळकार शब्दः वर्तते तस्य वर्तते विद्यमान ळकारः। कारद्वस्तुपादानेन अण ग्रहणेषु अण इण ग्रहणेषु, पुनः अत्र अण इण गृह्यते येषु, अत्र करणाधिकरणे ग्रहधातोः लिट् प्रत्ययः विधीयते। तर्हि अण इण ग्रहणेषु अर्थात् अण इण पूर्वस्य दीर्घोण, तर्हि अण वाहक सूत्रम् जायते। अस्माकं मध्ये किञ्चित् आगच्छति महोदय। न महोदय। महोदय, नाम सर्वं न आगच्छति।
जी को भी ध्वनि आ रही है मेरी? ध्वनिः श्रूयते किन्तु स्त्रीलिङ्ग इत्यत्र नकारः पृथक् लङ् इत्यत्र नकारः उभयोः मध्ये द्वन्द्वसमासे कया रीत्या अन्वयः जातः तस्मिन् एकवारं ज्ञापयन्तु। अच्छा, ये वहां से गड़बड़ी हो रही कि मेरे यहाँ से इसकी? कहाँ से? हाँ, आपके यहाँ से गड़बड़ी हो रही है। मेरे यहाँ से जरा से उनको मुकुल जी। अच्छा अच्छा, वाईफाई लगा गुरुजी? लगा तो है, हाँ। अब जा रही है, अभी बहुत देर से नहीं जा रही। पार्थ भी ये सुनाई दे रहा है? हाँ, ठीक है। अब सुन दोबारा क्या? तो हाँ, अयुण और लण अत्र ऋणापदं विद्यमान ऋकार बोधकं वर्तते, अतः अत्र द्वन्द्वसमासः जातः। तत्र लण अयुण इत्यस्य कुत्र अन्वयः वर्तते? विद्यमान ऋकारे, न तु ऋकारद्वये अन्वयः। अतः पुनः उच्यते यत् अण् इण् ग्रहणेषु तत्र ग्रहणशब्दस्य को अर्थः? गृह्यते अस्मिन् इति ग्रहणं। तत्र करणाधिकरणयोश्च इति सूत्रेण अधिकरणे लुट् प्रत्ययः विधीयते। अतः ग्रहणं सूत्रम्, अर्थात् अण् इति गृह्यते यस्मिन् सूत्रे तत्सूत्रे अण्पदे संदेहः जायते। यथा उरणरपरः ढ्रलोपे अणुदित सवर्णस्य च प्रत्ययः इत्यादि सूत्रेषु अणपदेन संदेहः जायते। ऋकारेण पूर्वऋकाराणां ग्रहणं भवेत् अथवा परऋकाराणां। पुनः अत्र उच्यते, अच्छा बहुत गैरत यही नहीं, आवाज आ रही? ध्वनि आई? आई। ये क्यों ऐसा हो रहा है? बीच बीच में नेटवर्क ड्रॉप हो रहा है और कोई दिक्कत नहीं है। तो इसको ऐसा करेंगे तो फिर इससे वो कर दीजिए। इसको एक बार इसमें भी ड्रॉप हो रहा है सर, मोबाइल का भी नेटवर्क देखना है, अच्छा अच्छा अप डाउन हो रहा है। अच्छा, तो ये हाँ हो सकता यही समस्या है। है, नेटवर्क का इशू कभी कभी आ जाता है। हालांकि दूसरा नेटवर्क हमने जोड़ दिया है, अब शायद ना है। एक बार ट्राई कर। हाँ, तो अण इण प्रत्याहार में अण इण प्रत्याहारेषु संदेहः। कथं संदेहः? यत्र
आदिरन्त्येन सहेता इति सूत्रं वर्तते। इदं सूत्रं संकेतग्राहकं सूत्रं वर्तते। अकारादिगणान्त समुदाये अणपदे शक्तिः। तर्हि संकेतः अकारादिगणान्त समुदाय घटक वर्ण निरूपित शक्तिः अणपदे वर्तते। तत्र संदेहः कथं? संदेहः तत्र भवति यत्र अनेकार्थबोधकः शब्दः स्यात्, तदा संदेहः भवति कस्य अर्थस्य बोधकः। आदिरन्तेन सहेता इति सूत्रेण तु अणपदे कस्य अर्थस्य शक्तिः तदा उच्यते अकारादिगणान्त समुदाय घटक वर्ण निरूपिता शक्तिः अणपदे। तर्हि अत्र संदेहः कथं? तदा उच्यते शक्तिग्रहणे संदेहः नास्ति, अण प्रत्याहारे संदेहः नास्ति। अत्र संदेहः कुत्र वर्तते? तात्पर्ये संदेहः वर्तते यत् कस्मिन् तात्पर्ये अणदिति इति सूत्रे अणपदम् आचार्येण उच्चारितम्, अत्र संदेहः। प्रत्याहारे संदेहः नास्ति। संदेहः कुत्र? तात्पर्ये संदेहः अस्ति। यदा अणप्रत्याहारः अत्र अणदिति सूत्रे वर्तते, तत्र अणपदेन चतुर्दश वर्णबोधक अण इत्यस्य ग्रहणं स्यात्, अथवा त्रिकवर्णबोधक अण इत्यस्य बोधः स्यात्। अस्मिन् तात्पर्यस्य संदेहः कुत्र भवति? यत्र नानाशक्यतावच्छेदको भवति तत्र तात्पर्ये संदेहः भवति। यथा हरिपदस्य शक्यतावच्छेदकाः नाना सन्ति, तत्र संदेहः भवति। सैन्धवमाने इत्यत्र शक्यतावच्छेदक नाना सन्ति, तत्र संदेहः भवति। तदा प्रकरणेन शक्तेः नियमनं भवति यत् एतदर्थ निरूपिता शक्तिः ग्राह्यः। कथं? तत्र यत् तात्पर्यं वक्तुः वर्तते तत्र तात्पर्ये संदेहे सति प्रकरणादिना शक्तिः नियन्त्रिता भवति। तथैव अत्रापि तात्पर्ये संदेहः अस्ति, न तु अण इण अयुण अण प्रत्याहारे संदेहः इण प्रत्याहार। अपितु तदा उच्यते किम्? अत्र तात्पर्ये संदेहः कुत्र भवति? यत्र नानाशक्यतावच्छेदकः स्यात्, तदा उच्यते अत्रापि नानाशक्यतावच्छेदकः वर्तते। तत्र नानाशक्यतावच्छेदकः कथं वर्तते? तत्र उच्यते यत् अण इत्यत्र एकत्र तु अकारादिगणान्त समुदाय घटक त्रिवर्ण वृत्ति अन्यतमत्वं शक्यतावच्छेदकम्। एकत्र अकारादिगणान्त समुदाय घटक चतुर्दश वर्ण वृत्ति अन्यतमत्वं शक्यतावच्छेदकम्। तत्र अण इत्यस्य शक्यतावच्छेदकं द्विविधं वर्तते। एकं शक्यतावच्छेदकम् अकारादिगणान्त समुदाय घटक त्रिवर्ण वृत्ति अन्यतमत्वम्। एकत्र शक्यतावच्छेदकं वर्तते अकारादिगणान्त समुदाय घटक चतुर्दश वर्ण वृत्ति अन्यतमत्वम्। अतः अत्र नानाशक्यतावच्छेदकत्वात् तत्र कस्मिन् अर्थे तात्पर्यं वर्तते तत्र तात्पर्ये संदेहः अस्ति। अतः यदा तात्पर्ये संदेहः स्यात् तदा उच्यते। अतएव संदेहात् अत्र टीकाकारैः भूतिकारैः उच्यते यत् संदेहात् अर्थात् कुत्र संदेहात्? तात्पर्य संदेहात्। संदेहात्मकः शाब्दबोधात्। शाब्दबोधस्तु भवति, संदेहः स्यात् तदा संदेहात्मकः शाब्दबोधः। शाब्दबोधे न किमपि काठिन्यं, परञ्च काठिन्यं कुत्र? तत्र निर्णयः न भवति। यस्मिन् अर्थे वक्तुः तात्पर्यं भवति तस्य निर्णयः न भवति। अतः
तात्पर्यस्य संदेहात् निर्णयात्मकः शाब्दबोधो न भवति। शाब्दबोधस्तु भवति, परञ्च कीदृशः शाब्दबोधः? निर्णयात्मकः शाब्दबोधः। यदा निर्णयात्मकः शाब्दबोधो भवति तदानीमेव कस्मिंश्चित् कर्मणि साधुत्वेन प्रवृत्तिः अथवा निवृत्तिः भवति इति धिया अत्र उच्यते। तत्र तात्पर्यसन्देहात् संदेहात्मकः शाब्दबोधः इति मते निर्णयात्मक शाब्दबोधा भावः। निर्णयात्मक शाब्दबोधो न भवति इति। अत्र तथैव उच्यते यथा पशुपदं वर्तते। पशुपदस्य कैश्चिदुच्यते पीतपशुः, नीलपशुः, रक्तपशुः। तत्रापि नानाशक्यता पीतपशुत्वं रक्तपशुत्वं नानाशक्यतावच्छेदकः। तत्रापि पशुकथनेन सन्देहः स्यात्, तदा उच्यते नहीं। तत्र पशुपदस्य पीतपदे शक्तिः नास्ति। पीतपशु अर्थनिरूपिता शक्ति पशुपदे नास्ति। रक्तपशु अर्थनिरूपिता शक्ति पशुपदे नास्ति। पशुपदे कस्यार्थस्य शक्तिः वर्तते? लोमवल्लाङ्गूल रूपार्थ निरूपिता शक्तिः पशुपदे वर्तते, न तु पीतपशु रक्तपशु इत्यर्थ निरूपिता शक्तिः। अतः तत्र कश्चन संदेहः नास्ति। अत्र तु संदेहः अस्ति यत् अन्यतमत्वं किं चतुर्दश वर्णवृत्ति अन्यतमत्वम् अथवा त्रिवर्णवृत्ति अन्यतमत्वम् इति संदेहः अस्ति। तत्र भौतिकारेण उक्तं त्रिकवृत्ति चतुर्दश वृत्तिः व्याप्य व्यापकयोः अन्यतमत्वयोः एव संकेततावच्छेदकतायाः कल्पनेन नानाशक्तिकत्वात् संदेहः। अतः अत्र संदेहे सति व्याख्यानतः निर्णयः कर्तव्यः। अत्र व्याख्यानतः इत्यत्र तृतीयार्थे तसिः वर्तते। व्याख्यानेन इति व्याख्यानतः, तृतीयार्थे तसिः, न तु पंचम्यर्थे तसिः, तृतीयार्थे तसिः। तर्हि व्याख्यानतः इत्यस्य व्याख्यानेन विशेषप्रतिपत्तिः विशेषज्ञानं तत्र कर्तव्यम्। यतो हि संदेहात् शास्त्रमिति अध्याहारः, शास्त्रमित्यस्य अध्याहारः कर्तव्यः। संदेहात् शास्त्रम् अलक्षणम्, अर्थात लक्षणं न भवति। अत्र संदेहः मया उक्तं यत् संदेहः अत्रापि विरुद्ध कोटिद्वयावगाहि ज्ञानम् अत्रापि वर्तते। एकत्र त्रिकवर्णवृत्ति अन्यतमत्वम्, एकत्र चतुर्दश वर्णवृत्ति अन्यतमत्वम्। तत्र विरुद्धकोटिद्वयावगाहि ज्ञानस्य अत्रापि सत्त्वात् अण इत्यत्र संदेहः अस्ति। अतः तत्र व्याख्यानेन विशेषप्रतिपत्तिः विशेषनिर्णयः कर्तव्यः। यतो हि इत्यस्य अर्थः यतो हि संदेहात् शास्त्रमत्र मध्ये अध्याहारः कर्तव्यः। संदेहात् शास्त्रम् अलक्षणं, लक्षणं न भवति। अस्याः परिभाषायाः व्याख्यानं क्रियते मूले विशेषस्य अन्यतराद्यर्थरूपस्य, विशेषस्य अन्यतर आदि, अत्र आदिशब्दः वर्तते। तत्र अन्यतर द्वयोर्मध्ये एकस्य निर्धारणं, तत्र अन्यतर शब्दस्य प्रयोगः। तर्हि आदिपदेन किं गृह्यते? विशेषस्य अन्यतर रूपार्थस्य इत्येव वक्तव्यं। तदा आदिपदेनापि किमपि गृह्यते, तदा आदिपदेन अन्यतम इत्यस्य। अतः विशेषस्य अन्यतर अन्यतम रूपार्थस्य व्याख्यानात् अव्याख्यानं च कस्य व्याख्यानं? तत्र उच्यते शिष्टकृत व्याख्यानात्।
अत्र पुनः संदेहः शिष्टः कः यः सज्जनपुरुषः सशिष्टः तदा उच्यते नहीं तेन शास्त्रनिर्णयः कथं भविष्यति। तत्र शिष्ट अयमपि कश्चन पारिभाषिकः शब्दः वर्तते तदा भूतिकारेण शिष्ट इत्यस्य व्याख्या क्रियते निखिल शब्द धर्मिक साधुत्व प्रकारक यथार्थ ज्ञानवान शिष्टः यथा सर्वे शब्दाः साधवः। तत्र अस्मिन् ज्ञाने विशेष्य वर्तते शब्दः अथ च साधुत्वमिति प्रकारः वर्तते। अतः शब्द निखिल शब्द धर्मी अर्थात विशेष्य निखिल शब्द धर्मिक निखिल शब्द विशेष्यक साधुत्व प्रकारकम यत् ज्ञानम तद ज्ञानवान यह पुरुषः अर्थात यह पुरुषः निखिल शब्द ज्ञानवान वर्तते स एव पुरुषः शिष्टः। तत् एतादृश शिष्ट कृतेन यत् व्याख्यानं तदेव व्याख्यानं किं भवति निर्णायकं भवति। तेन व्याख्यानेन प्रतिपत्तिः निश्चयः कर्तव्यः यतो हि संदेहात् शास्त्रम् अलक्षणम्। अलक्षणम् इत्यत्र अर्थः वर्तते अननुष्ठापकम्। तत्र अननुष्ठापकम् इत्यस्य को अर्थः तदा उच्यते भूतिकारेण शब्द विशेष धर्मिक साधुत्व प्रकारक निश्चय जनकत्वा भाववन्न। शब्द विशेष धर्मिक साधुत्व प्रकारक निश्चय यथा शुद्ध्युपास्यः इति उच्यते। तत्र शुद्ध्युपास्यः इत्यस्य यत् साधुत्वं वर्तते तत् साधुत्वं प्रतिपादयति इको यणचि। इको यणचि इत्यस्य शास्त्रत्वं सम्पादयति तस्मिन्निति निर्दिष्टे पूर्वस्य। तर्हि तस्मिन्निति निर्दिष्टे पूर्वस्य इति सह कृत इको यणचि इति सूत्रं साधुत्व प्रकारक ज्ञान जनकम। अतः शब्द विशेष अर्थात शुद्ध्युपास्य इति शब्द विशेषः शब्द विशेष धर्मिक साधुत्व प्रकारक निश्चय जनकम यत् शास्त्रम। और यत् शास्त्रम निश्चय अजनकम वर्तते तदेव अननुष्ठापकम। यत् शास्त्रम निश्चय जनकम वर्तते तत् शास्त्रम अनुष्ठापकम भवति। अतः शास्त्रम अनुष्ठापकम वर्तते अर्थात शास्त्रम निर्णय जनकम वर्तते। कीदृशम शब्द विशेष धर्मिक साधुत्व प्रकारक ज्ञान जनकम यत् शास्त्रम तत् शास्त्रम अनुष्ठापकम शास्त्रम वर्तते। परंच यत्र शास्त्रे संदेहः यदि भवति तदा तत्र निर्णय जनकत्वाभावात् तत्र अननुष्ठापकता विद्यते। अतः तस्य अननुष्ठापकत्वस्य परिहारः व्याख्यानेन कर्तव्यः यतो हि शास्त्रस्य निर्णयजनकत्व औचित्यात्। यतो हि शास्त्रे निर्णयजनकता वर्तते तत्र तस्यैव औचित्यं वर्तते। अतः असंदिग्ध अनुष्ठान सिद्ध्यर्थे अत्र शास्त्रे संदिग्धोच्चारण रूप आचार्य व्यवहारेण संदेह निवृत्तेः व्याख्यानातिरिक्त निमित्तानपेक्षत्वं बोध्यते इति। अत्र असंदिग्ध इत्यस्य न विद्यते संदिग्धम। संदिग्धम नाम संदेहः। अत्र संदिः अक्ता प्रत्ययः भावे वर्तते तर्हि संदिग्धः नाम संदेहः। तत्र न विद्यते संदेहः यस्मिन् असंदिग्धं किं शास्त्रम्।
असंदिग्धम असंदिग्धम यत् अनुष्ठानम अत्र असंदिग्ध इत्यस्य अनुष्ठाने समानाधिकरण्येन अन्वयः कदा भवति यतो हि अत्र भावे अक्तः प्रत्ययः वर्तते अतः तत्र हर्षाद्यजन्तं स्यात् अथवा बहुव्रीहि समासः भवेत् असंदिग्धं न विद्यते संदिग्धं यत्र न्यस्त्यर्थानां वाच्यवाच्योत्तरपदलोपः अत्र बहुव्रीहि समासः क्रियते अथवा असंदिग्धम् अस्ति अत्र इति असंदिग्धम् उभयथा बहुव्रीहि समासं कृत्वा अथवा तत्र हर्षाद्यजन्तम् इति मत्वा तत्र असंदिग्धम् इत्यस्य अनुष्ठानेन सह समानाधिकरण्यम् उपपाद्यते तथैव असंदिग्ध अनुष्ठान सिद्ध्यर्थे अत्र शास्त्रे संदिग्ध रूप आचार्य व्यवहारेण आचार्यस्य संदिग्धोच्चारणं जातं यत् अण इति कथनेन प्रत्याहारद्वयस्य सिद्धिः भवति तत्र केन प्रत्याहारेण कुत्र कस्य ग्रहणं भवेत् तदा उच्यते व्याख्यानेनैव निर्णयः कर्तव्यः वस्तुतः संदेह निवृत्तिः व्याख्यानातिरिक्त नियमेनापि भवितुं शक्नोति यथा अयुण् इत्यत्र ड़कारः वर्तते लण् इत्यत्र ड़कारः वर्तते तर्हि संदेहः कथं लण् इत्यत्र कश्चन अन्यः वर्णः स्यात् संदेहः एव न स्यात् अण् यथा यत्र त्रिवर्णस्य बोधकः अण् चतुर्दश वर्णबोधकः अण् तत्र अण् इति न स्यात् अङ् इति स्यात् अङ् प्रत्याहारः स्यात् लण् इत्यत्र अङ्गा इति उच्चारणं स्यात् तथा अङ् इति कथनेनापि निर्णयः भवितुं शक्यते वर्णान्तरः अनुबन्धे वर्णान्तरः निवेशनीयः तेनापि संदेहस्य निवृत्तिः भवितुं शक्नोति परञ्च अयं प्रकारः भाष्यकारेण नोक्तः अत्र उक्तं विशेषप्रतिपत्तिः शिष्टकृत व्याख्यानात् अर्थात् अत्र शिष्टपदेन व्याकरणपरम्परायाम् अस्माभिः भाष्यकारैः यदुच्यते तदेव अस्माकं प्रमाणं न केनापि अन्येन प्रकारेण संदेहस्य निर्णयः कर्तव्यः संदेहस्य निवारणम् अन्य केनापि प्रकारेण न कर्तव्यम् अपितु व्याख्यानेनैव अर्थात् भाष्यकृत व्याख्यानेनैव संदेहः निवारणीयः इति तत्र तात्पर्यम् यतो हि संदेहस्य निवृत्तिः अन्येनापि प्रकारेण कर्तुं शक्यते अतएव उच्यते यत् संदिग्धोच्चारणरूप आचार्यव्यवहारेण संदेह निवृत्तेः व्याख्यानातिरिक्त निमित्तानपेक्षत्वम् व्याख्यानातिरिक्त ये उपायाः वर्तन्ते यथा मया उक्तं तत्र अनुबन्धस्यैव परिवर्तनं भवेत् लण् इत्यत्र लङ् इति उच्यते तदा अणुदित् सूत्रे अङ्गुदिति सूत्रे इति स्यात् तदापि संदेह निवृत्तिः भवितुं शक्नोति परञ्च अयम् उपायः भाष्यकारेण न प्रदर्शितः अतः अत्र उच्यते कि संदेह निवृत्तेः व्याख्यानातिरिक्त निमित्त अनपेक्षत्वम् अर्थात् भाष्यकृत व्याख्यानेनैव संदेहस्य निवृत्तिः कर्तव्या तत्र किं व्याख्यानं यत् तेन अणुदित् सवर्णस्य इत्येतत् परिहाराय अणुदित् इति सूत्रं विहाय अन्यत्र सर्वत्र अणपदं त्रयाणां वर्णानां बोधकं यत् अणपदं तस्यैव ग्रहणं कर्तव्यम् अणुदित् सूत्रे अणपदेन चतुर्दश वर्णानामेव बोधः कर्तव्यः तेन अणुदित् सवर्णस्य इति एतत् परिहाराय पूर्वेण अणग्रहणं परेण इणग्रहणम् इण च सर्वत्र
परेणैव ग्रहणम्। तत्र अचिष्णुधातु भ्रुवां युवोः प्रियङ्गु तत्र युवोः इति उच्यते। तो युवोः यदि इणपदेन इ उ इत्यस्य ग्रहणं स्यात् तदा इणोः इत्येव उच्येत। परञ्च तत्र तत्र लाघवं वर्तते, अतः उच्यते अत्र युवोः इत्यत्र इकार उकारस्य ग्रहणं बोधः भवति, परञ्च इण् कथनेन तत्र बोधः न क्रियते। अनेन ज्ञायते यत् इण् पदेन सर्वत्र लण् प्रत्याहारपर्यन्तवर्णानामेव ग्रहणं भवति। एवमेव व्याख्यानेन तदतिरिक्तप्रमाणेन वा सन्देहनिवृत्तिः प्राप्ता। भूतिकारैः लिख्यते व्याख्यानेन तद अतिरिक्त प्रमाणेन वा संदेह निवृत्तिः प्राप्ता। तत्र व्याख्यानात् जायमान संदेह निवृत्तेः एव प्रकृतशास्त्र प्रवृत्ति प्रयोजकत्वम् इति बोधनाय। अतएव व्याख्यानेनैव निर्णयः कर्तव्यः। तत्र उच्यते अतएव हृदयस्य इति सूत्रे लेखोच्चारण सामर्थ्यात् लेख इति घयन्ते तात्पर्यं प्राप्नोति। तथापि ज्ञापक परभाष्य व्याख्यानेन अनन्त एव लेख पदस्य तात्पर्यम् अवधार्यते न तु घयन्ते। अत्र किमस्ति हृदयस्य हृल्लेख यदर्ण लाशेषु। तत्र हृदयस्य हृल्लेख यदण् तत्र लेख शब्दोऽपि अत्र उच्चरितो विद्यते। अण इति प्रत्ययस्यापि उल्लेखो वर्तते। तर्हि लेख यदि अणन्त वर्तते तर्हि अण इति प्रत्ययेनापि लेख इत्यस्यापि बोधः भविष्यति। कथम् अत्र पृथक्त्वेन लेख शब्दस्य ग्रहणं क्रियते? तदा कैश्चिदुच्यते यत् लेख इति लिख धातोः घञ् प्रत्ययः वर्तते, अतः लेख शब्दः तत्र पृथक्त्वेन आचार्येण उच्चारितः, अण् इति पृथक्त्वेन आचार्येण उच्चारितः इत्यपि समाधानं कर्तुं शक्यते। लेख शब्दः घयन्त शब्दः, अथ च अण् इति तस्मात् अण् इति पृथक्त्वेन आचार्येण व्यवहृतः। परञ्च भाष्यकारेण एवं न प्रादर्शि, एवं न अवोचि। भाष्यकारेण अत्र प्रतिपादितं यत् लेख शब्दोऽपि अनन्तः। पुनः अण् इत्यस्यापि ग्रहणं लेख इत्यस्यापि ग्रहणं। तदा उच्यते अत्र हृदयस्य सूत्रे लेखोच्चारण सामर्थ्यात् लेख इति घयन्ते तात्पर्यं प्राप्नोति। तथापि ज्ञापक पर भाष्य व्याख्यानेन अनन्त एव लेख पदस्य तत्तात्पर्यम् अवधार्येते न तु घयन्ते। लेख पदेन अनन्त लेखस्य एव ग्रहणं भवति। तथा च यथोत्तरं मुनीनां प्रामाण्यम् इति वचनमपि एतत् सिद्ध्यर्थम् अनुवादकम्। यथोत्तरं मुनीनां प्रामाण्यम् इत्यस्य उत्तरोत्तर मुनि अभिप्रेते अर्थे पूर्व मुनीनां तात्पर्यम् इत्येव अर्थः, न तु पूर्व मुनीनां। तत्र कथं भाष्यकारेण एवम् उक्तं? तत्र लेख ग्रहण सामर्थ्यात् तत्र एका परिभाषा ज्ञाप्यते तत्र भाष्यस्य, तत्र तात्पर्यम् अन्यदस्ति। तत्र उत्तरपदविधौ तदन्तग्रहणं न। इयं परिभाषा अनेन ज्ञायते। अतः भाष्यस्य यत् तात्पर्यं तत् पृथक् तात्पर्यं। लेख शब्दस्य ग्रहणम् अण् प्रत्ययस्य ग्रहणं पृथक्त्वेन तस्य चारितार्थ्यम् अस्माभिः घयन्त इति कथनेन पृथक् पृथक्तया कर्तुं शक्यते। परञ्च तत्र भाष्यस्य किं तात्पर्यम् इति अस्माभिः वक्तुं न शक्यते। अतः आचार्येण उक्तं यत् भाष्यकृत व्याख्यानेनैव
अस्माभिः अयं निर्णयः कर्तव्यः। यतोहि भाष्यकारैः यदुच्यते तत्र कश्चन तत्र विशेषः भवति। अतः व्याकरणशास्त्रे यथोत्तरं मुनीनां प्रामाण्यम् उत्तरोत्तरं मुनीनां प्रामाण्यं वर्तते, तत्रैव पूर्व मुनीनां तत्र तात्पर्यं भवति इति। अत्र अभी अस्ति कालः अस्ति आचार्याः हाँ भोजनस्य अवकाशः भवति अनन्तरं तादृशी अन्यकक्षा अन्यकक्षादि अस्ति। आवाज तत्र स्पष्टता ध्वनौ नास्ति। इदानीं भोजनकालः समागतः वर्तते। अच्छा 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 भवति स्यात्। अच्छा अच्छा तर्हि इदानीम् अस्माकं कक्षा वर्तते। अच्छा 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 अस्माकं किञ्चित् कालाय भवेत् इदानीम्। अच्छा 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 तथैव यथा अण्प्रत्याहारः यदा अस्माभिः उच्यते तत्रापि आदिरन्तेन सहिता इति सूत्रम् अस्माभिः दृष्टं, तस्य अर्थः दृष्टः। तत्रापि आदिपदस्य को अर्थः, अन्त्यपदस्य को अर्थः, अस्यापि कश्चन विशेष अर्थः वर्तते। आदिरन्तेन सहिता इत्यत्र आदिपदस्य अन्त्यपदस्य, यतोहि अस्माभिः उच्यते यस्मात् पूर्वो नास्ति सा आदि यस्मात् परो नास्ति सा अन्त्यः, परञ्च अस्य अर्थः भूतिकारेण तत्र अतीव परिष्कृतः अर्थः आचार्येण कृतः। तत्र किं नाम आदित्वं किं नाम अन्त्यत्वं, तत्र स्वघटकत्व स्वघटकपूर्वत्वाभाववत्व स्वघटकोत्तरत्व एतत् त्रितय संबंधेन स्वविशिष्टत्वं स्वनिरूपित अन्तत्वं। यथा घट इति शब्दः वर्तते, तत्र घट इति शब्दे घकारः आदिः वर्तते और टकारश्च टकारोत्तरवर्ती अकारः अन्तः वर्तते। तर्हि घटक घकारः आदिः कथं, टकारोत्तर अकारः अन्तत्वं कथं, तदा उच्यते यत् स्वघटकत्व स्वघटकपूर्वत्वाभाववत्व स्वघटकोत्तरत्व एतत् त्रितय संबंधेन स्वविशिष्टत्वं स्वनिरूपित अन्तत्वं। किं नाम अन्तत्वं, यदि स्वनिरूपित स्वविशिष्टत्वं स्वनिरूपित अन्तत्वम्। अन्तस्य किं लक्षणं, स्वविशिष्टत्वं स्वनिरूपित अन्तत्वं। तत्र वैशिष्ट्यं च केन संबंधेन, तत्र त्रयः संबन्धाः वर्तन्ते। स्वघटकत्व, यथा टकारे टकारोत्तर अकारः वर्तते, अयम् अकारः अन्तः वर्तते। कथं, तत्र स्वपदेन घट इति गृह्यते, तत्र घटकत्वं सर्वत्र वर्तते, घकारेपि अकारेपि टकारेपि अकारेपि चतुर्षु वर्णेषु घटकत्वं वर्तते। तर्हि स्वघटकत्वं टकारोत्तरवर्ती अकारेपि विद्यते। द्वितीयः सम्बन्धः वर्तते स्वघटकपूर्वत्वाभाववत्व, स्वपदेन घट इति समुदायः, तद् घटकपूर्वत्वाभाववत्व। पूर्वत्वाभाववत्वं कुत्र वर्तते, पूर्वत्वाभाव इत्यस्य किं तात्पर्यं, पूर्वे नास्ति, टकारोत्तरवर्ती अकारः कस्माच्चित् पूर्वो नास्ति, तत्र पूर्वत्वाभावत्वं वर्तते। यदि टकारोत्तर अकारात् परः कश्चन वर्णः स्यात् तदा सः अकारः
पूर्ववान् अकारः स्यात् तर्हि अन्तिमः सः एव भवति यस्मात् परः कश्चन न स्यात् अर्थात् तत्र स्वघटकपूर्वत्वाभावत्वं वर्तते अथ च स्वघटकोत्तरम् उत्तरत्वमपि विद्यते अतः एतत् त्रितयसम्बन्धेन स्व अर्थात् घट अस्य समुदायस्य अनेन सम्बन्धेन सम्बन्धत्रयेण अकारे सम्बन्धः वर्तते अकारे सम्बन्धिता वर्तते सम्बन्धः कुत्रचित् सम्बन्धः सम्बन्धितायाः नियामकः भवति कुत्रचित् सम्बन्धः वृत्तितायाः नियामकः भवति वैयाकरणसम्प्रदाये सम्बन्धस्य लक्षणं यथा मंजूषायाम् उक्तं सम्बन्धो हि सम्बन्धिभ्यां भिन्नः दुष्टः विशिष्टबुद्धिनियामकः तत्र आश्रयत्वेन विशिष्टबुद्धिनियामकः इति मंजूषायाम् उक्तम् परञ्च आश्रयत्वेन विशिष्टबुद्धिनियामकः अयं सर्वत्र न संघटते यथा राज्ञः पुरुषः इत्यत्र स्वस्वामिभावसम्बन्धः आश्रयतायाः नियामकः नास्ति दुष्टः वर्तते सम्बन्धिभ्यां भिन्नः वर्तते विशिष्टबुद्धिनियामकः वर्तते परञ्च आश्रयतया विशिष्टबुद्धिनियामकः इति नास्ति यथा आधाराधेयभावसम्बन्धः सम्बन्धिभ्यां भिन्नः दुष्टः विशिष्टबुद्धि आश्रयत्वेन विशिष्टबुद्धिनियामकः अत्र तु अस्ति अतः परमलघुमंजूषायाम् आश्रयतया विशिष्टबुद्धिनियामकः इति उक्तं परञ्च यदा सिद्धान्तमंजूषायां तत्र आश्रयतया इति पदं न निविष्टम् आचार्येण तत्र उक्तं यत् सम्बन्धो हि सम्बन्धिभ्यां भिन्नः दुष्टः विशिष्टबुद्धिनियामकश्च यतोहि राज्ञः पुरुषात्र अर्थः स्वस्वामिभावसम्बन्धः ससम्बन्धः आश्रयत्वेन विशिष्टबुद्धिनियामकः अर्थात् अनेन सम्बन्धेन स्वस्वामिभावसम्बन्धेन राजपुरुषपदार्थयोः आधाराधेयभावो न भवति यथा संयोगसम्बन्धेन विधेय आधार आधेयोः वृत्तिता भवति तथा स्वस्वामिभावसम्बन्धेन राजवान् पुरुषः न भवति पुरुषवान् राजा न भवति सम्बन्धिता भवति तथैव अत्रापि यः सम्बन्धः वर्तते सम्बन्धोऽपि सम्बन्धितायाः नियामकः तत्र स्वघटकत्वं स्वघटकपूर्वत्वाभावत्वं स्वघटकोत्तरत्वम् इति त्रितयसम्बन्धेन स्वविशिष्टत्वं कुत्र वर्तते अन्ते वर्तते तथैव आदित्वं कुत्र किं नाम आदित्वं तदा तत्रापि वक्तव्यं यत् स्वघटकत्व स्वघटकोत्तरत्वाभावत्व स्वघटक पूर्वत्व एतत् त्रितय संबंधेन स्वविशिष्टत्वं स्वादित्वम् अर्थात यथा घट इति सकारः आदिः वर्तते तत्रापि अयं प्रथमः संबंधः वर्तते स्वघटकत्वं तत्र स्वघटकत्वं वर्तते घकारे स्वघटकोत्तरत्वाभाववत्व घकारे स्वघटक उत्तरत्वाभाववत्वं वर्तते यतोहि घकारः उत्तरः नास्ति घकारात् पूर्वः कश्चन नास्ति तर्हि घकारे उत्तरत्वाभाववत्वं वर्तते अथ च स्वघटकत्वं स्वघटकोत्तरत्वाभाववत्व स्वघटकपूर्वत्वमपि विद्यते स्वघटकोत्तरत्वाभाववत्वमपि विद्यते स्वघटकत्वमपि विद्यते अतः घकारे आदित्वं वर्तते अथ च टकारोत्तरवर्ती अकारे अन्तत्वमपि वर्तते अतएवत्र घट समुदाये आदित्व अन्तत्व व्यवहारः जायते परञ्च यत्र एक एव शब्दः स्यात् तत्र आदित्व अन्तत्व व्यवहारः कथं स्यात् तदर्थम एव आद्यन्तपदे कस्मिन् इति सूत्रम्
भगवता पाणिनिना लिखितं यत् एकस्मिन्नपि आदित्वम् अन्तत्वम् इति व्यवहारः भवेत्, यतोहि यः आदिशब्दस्य अर्थः वर्तते, अन्तशब्दस्य अर्थः वर्तते, सः अर्थः अत्र न संघटते। अतः अतएव व्यपदेशिवद् एकस्मिन् इति परिभाषा अत्र। व्यपदेशिवत् एकस्मिन् एकस्मिन् व्यपदेशिवत् अर्थात व्यपदेशः अस्ति अस्य स व्यपदेशी, व्यपदेशिना तुल्यं व्यपदेशिवत्। व्यपदेशः अर्थात विशिष्ट अपदेशः, अपदेशः व्यवहारः, विशिष्ट व्यवहारः यत्र क्रियते तद्वत् एकस्मिन्नपि अर्थात असहायेपि तथा व्यवहारः कर्तव्यः। तस्मात् आदिरन्तेन सहिता इति सूत्रस्य आदिशब्दस्य को अर्थः, अन्त्यशब्दस्य को अर्थः, आदिरन्तेन सहिता इति सूत्रस्य को अर्थः, आदिरन्तेन सहिता इति सूत्रस्य प्रत्याहारे कथं सन्निवेशः इत्यादि निसन्देहं शाब्दबोधः तत्रैव भवितुं शक्नोति यदा टीकायाः आश्रयः क्रियते, यतोहि टीका वस्तुतः पथप्रदर्शिका भवति। अतएव यथा अर्थवत् सूत्रे उक्तं यत् संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति, तर्हि तत्रापि प्रत्ययान्त तदादि भिन्नम् अर्थवत् शब्दस्वरूपं तत्र तदन्तग्रहणं कथं क्रियते, तत्रापि संज्ञा विधेया वर्तते। अतः उच्यते यत्र संज्ञानिष्ठोद्देश्यता निरूपित विधेयता प्रयोजकं साक्षात् उद्देश्यता प्रयोजकं यत्र प्रत्ययपदं स्यात् तत्र तदादिविधिश्च तदन्तविधिर्न भवति इत्यादि भावाः अस्माभिः कथं ज्ञायते, टीकया एव ज्ञायते। अतः टीकायाः टीकाम् आश्रित्य यः विषयः सोमनाथ संस्कृत विश्वविद्यालयस्य विद्वद्वरेण्याः आचार्याः व्याकरणविभागस्य प्रोफेसर् सोमनाथ प्रोफेसर् विनोद कुमार झा वर्याः ये यान् विषयान् अत्र चितवन्तः स्वीकृतवन्तः, यं विषयम् आश्रित्य इयम् अद्यतनीया संगोष्ठी तैः सम्पादिता, तत्र अतीव वियोगिनी गोष्ठी वर्तते। अनया गोष्ठ्या मयापि कश्चन विषयः दृष्टः अवलोकितः, तदर्थं तान् प्रति कार्तज्ञं बिभर्मि। अथ च व्याकरणविभागे ये आचार्याः वर्तन्ते तान् सर्वान् नमामि, तान् तेभ्यः सर्वेभ्यः धन्यवादाः मंगलवचांसि प्रदीयन्ते। अथ च अत्र उपस्थिताः अस्माकं ये पि आत्मीयाः विद्वांसः प्रतिभागिनः विदुष्यः प्रतिभागिन्यश्च ताभ्यः तेभ्यः सर्वेभ्यः सर्वाभ्यश्च मंगलवचांसि धन्यतावचांसि शुभकामनाश्च प्रदीयन्ते इति उक्त्वा पुनः अत्र उपस्थितान् सर्वान् नत्वा नामम् अत्रैव विरमामि। जयतु संस्कृतं, जयतु भारतम्। जय सोमनाथ। जय सोमनाथ। परिभाषेन्दुशेखरस्य या प्रथमा परिभाषा विद्यते व्याख्यानतो विशेषप्रतिपत्तिः सन्देहात् लक्षणम् इति परिभाषाम् आश्रित्य या भूतिटीका वर्तते तां भूतिटीकाम् आश्रित्य तत्र व्याख्यानं महत्वपूर्णं व्याख्यानं जातं त्रिपाठी महोदयान्। अद्य अहम् अन्यत्र गतवान् आसम्, ततः आगम्यानन्तरं यत् मया श्रुतं बोधेन विषयः यत् प्रतिपादनं वर्तते तत् प्रतिपादनं बहु स्पष्टं वर्तते। तत्र कः आदि भवति अंतः भवति तत्र त्रयः सम्बन्धः वर्तन्ते।
आश्रयत्वसम्बन्धः यः स्वीक्रियते सः आश्रयत्वसम्बन्धः सर्वत्र न भवति। तर्हि तत्र एकः सम्बन्धः सम्बन्धितः सम्बन्धः तत्र यः वर्णः आदि भवति यस्य अन्तः वर्णः भवति स्वघटकत्वं चित्ते तत्र यः अन्तिमः वर्णः वर्तते ततः परम् अन्यः वर्णः न स्यात्। यः आदिवर्णः वर्तते अन्यः कश्चन वर्णः स्यात्। यः अन्तिमः वर्णः वर्तते ततः परम् अन्यः वर्णः न स्यात्। पुनश्च आदिरन्ते बन्धेत इति सूत्रस्य अर्थः वर्तते तस्य प्रत्येकरूपेण साधनं जातं। तस्य अर्थवदधातुः प्रत्ययः प्रातिपदिकं सूत्रं वर्तते। तेनापि सूत्रेण प्रातिपदिकसंज्ञा विधीयते। अप्रत्ययः इत्यस्य आवृत्तिः भवति तथा च आवृत्तिपरकः यः अप्रत्यय इति शब्दः वर्तते तत्र प्रत्ययग्रहणे तदादिस्तदन्तस्य ग्रहणे इति परिभाषया तदादि विशिष्टस्य तदन्तस्य अर्थात् प्रकृतिप्रत्यययोः समुदायस्य तत्र ग्रहणं भवति। किन्तु तत्र एका अन्या अपि परिभाषा विद्यते तस्यापि लोकप्रत्ययग्रहणे एषा परिभाषा विद्यते। तर्हि अनया परिभाषया अत्र तदादि विशिष्टस्य तदन्तस्य न स्यात्। तर्हि अत्र किं कारणं वर्तते यत् अप्रत्ययशब्देन अप्रत्ययान्तस्य ग्रहणं भवति तत्सर्वम् अत्र प्रतिपादितम्। अत्र संज्ञाविधौ यदि प्रत्ययस्य यदि संज्ञा क्रियते केवलं प्रत्ययस्य यदि संज्ञा क्रियते तर्हि तत्र तदादि तदन्तस्य लोकप्रत्ययः परिभाषायाः प्रवृत्तिर् न भवति। अर्थात् यत्र संज्ञायाः उद्देश्यं यत्र प्रत्ययः भवति तत्र आदिविधे तत्र प्रत्ययग्रहणे इति परिभाषायाः प्रवृत्तिः न भवति। किन्तु प्रथमधातुः प्रातिपदिकम् इति सूत्रेणया संज्ञा क्रियते तत्र नित्यभूतः यः शब्दः वर्तते नित्यभूतः यः अर्थः गृह्यते सः अर्थवत् स्वरूपं वर्तते। तत्र प्रत्ययस्य मुख्यत्वं नास्ति। तत्र गौणत्वेन तत्र प्रत्ययः आगच्छति। तस्मात् कारणात् संज्ञाविधौ प्रत्ययग्रहणे यस्मात् परिभाषायाः अत्र तत्सर्वम् इतः पूर्वमपि बहु महत्त्वपूर्णं व्याख्यानं सञ्जातम्। एतद् व्याख्यानम् अस्माकं सर्वेषां कृते बहु लाभकरः सञ्जातः। पुनः पुण्येन अहं भवतां प्रति धन्यवाद वचांसि निवेदयामि। इनमें उक्त्वा अहम् अग्रे विरमामि। जय सोमनाथ। पुनरेकवारम्। मैं फिर अनुमति है जी, जी, सर, अभी इसको बंद करो।